अत गणेशाष्टकम्। विनायकैकभावना समर्चना समर्पितम् प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकम् यदर्पितम् समर्पितम् नवन्यधान्यनिर्मितम् न खण्डितम् न खण्डितम् न खण्डमण्डनम् कृतम् सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितम् निरञ्जनम् च निर्गुणम् निराकृतिम् च निष्क्रियम् सदात्मकम् चिदात्मकम् सुखात्मकम् परम् पदम् भजामि तम् गजाननम् स्वमाययात्तविग्रहम् गणाधिपत्वमष्टमूर्तिरीश सूनुरीश्वरः त्वमम्बरम् च शम्बरम् धनञ्जय प्रभज्वनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरः चराचर प्रचार हेतुरन्तराय शान्तिकृत् अनेकदन्तमालनीलमेकदन्तसुन्दरम् गजाननम् नुमो गजाननामृताब्धिमन्दिरम् समस्तवेदवादसत्कलापमन्दिरम् परम् महान्तराय दुस्तमश्चमार्कमाश्रितोदरम् सरत्नहेमघण्टिका निनादनूपुरस्वनैः मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमित्ततोऽङ्गतोऽङ्गथेयि थेयि शब्दतो विनायकः शशाङ्कशेखराग्रतः प्रणृत्यति नमामि नागनायकैकनायकम् विनायकम् कलाकलापकल्पना निदानमादिपूरुषम् गणेश्वरम् गुणेश्वरम् महेश्वरात्मसम्भवम् स्वपादमूलसेविनामतारवैभवप्रदम् भजे प्रचण्डतुन्दिलम् सदन्तशूकभूषणम् सनन्दनादिवन्दितम् समस्तसिद्धसेवितम् सुरासुरौघयोः सदा जयप्रदम् जयप्रदम् समस्तविघ्नघातिनम् स्वभक्तपक्षपातिनम् कराम्बुजातकङ्कणः पदाब्जकिङ्किणीगणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकस्तु तारको भवार्णवादनेकदुर्ग्रहच्छिदेकविग्रहः यो भक्तप्रवणः परावरगुरोः स्तोत्रे गणेशाष्टकम् शुद्धः संयतचेतसा पठेत् नित्यम् त्रिसन्ध्यम् पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा शारदा स्याताम् तत्परिचारिके किल तदा कामणानाम् कथाः।